ಎಲ್ಲರಿಗೂ ನಮಸ್ಕಾರ ನಾನು ಈಗ ಶ್ರೀ ಶಂಕರಾಚಾರ್ಯ ವಿರಚಿತ ಶ್ರೀ ಸೌಂದರ್ಯ ಲಹರಿಯ ಹತ್ತನೇ ಭಾಗ ಅಂದರೆ ತೊಂಬತ್ತೊಂದನೇ ಶ್ಲೋಕದಿಂದ ನೂರನೇ ಶ್ಲೋಕದವರೆಗೂ ಪಾರಾಯಣ ಮಾಡ್ತಾ ಇದ್ದೇನೆ ಕಲಿಯಲು ಆಸಕ್ತಿ ಇರುವವರು ಇದರ ಜೊತೆ ಕೇಳಿ ಕೇಳಿ ಹಾಡಿ ಹಾಡಿ ಕಲಿತುಕೊಳ್ಬೋದು ಪದನ್ಯಾಸ ಕ್ರೀಡಾ परिचयमिवारब्धु मनसः स्खलन्तस्थे खेलं भवनकलहंसा न जहती अतस्तेषां शिक्षां सुभगमणिमञ्जीररणितः चलादाचक्षाणं चरणकम् चारुचरिते अरालाकेशेषु प्रकृतिसरला मन्दहसिते चित्ते दृशदुपलशोभा कुचतटे भृशं मध्ये थुरुरसिचारोहविषये जगत्रातुं शम्भोर्जयति करुणा काचिदरुणा <multifon ideally> पुरा पुरारातेरन्तः पुरमसि ततच्वरणयोः सपर्यामर्यादा तरलकरणा नाम सुलभा तथा हे ते नीताः शतमखमुखा सिद्धिमतुलां तव द्वारोपान्त स्थितिभिरणिमाद्याभि अमर गतस्ते मञ्चत्वं द्रुहिणहरिरुद्रेश्वरभृतः शिव स्वच्छाय घटितकपट पता प्रच्छदपटः त्वदीयानां भासां प्रतिफलनरागारुणतयः रसैव दृशा दोग्विकुतुकम् कलङ्कः कस्तूरी रजनिकरबिम्बं जलमयं कलाभिकर्पूरैर्मतकरण्डं निबिडितम् निबिडितं। स्तद्भोगेन प्रतिदिनमिदं रिक्तकुहरं विधिर्भूयो भूयो निबिडयति नूनं तव कृते कलत्रं वैधात्रं कति कति भजन्ते न कवयः श्रियो देव्या को वा न भवति पतिः महादेवं हित्वा तव सति सती नामचरमे चाभ्यामासङ्गः कुरवकतरो रप्य सुलभः गिरामाहुर्देवीं द्रुहिण गृहिणीमागमविदो हरे पत्नीं पद्मां हरसहचरीमद्रितनया तुरीया कापि त्वं दुरधिगमनिसीममहिमा महामायाविश्वं भ्रमयसि परब्रह्म महिषी सरस्वत्या लक्ष्म्या विधिहरिसपत्नो विहरते रते पाते व्रत्यं शिथिलयति रम्येण वपुषा चिरं जीवन्नेव क्षपितपशुव्यापाशौ व्यतिकरः परा रसयति रसं त्वद्भजनवान् वा प्रदीपज्वालाभिर्दिवसकरनीराजनविधिः सुधासूतोश्चन्द्रोपल जललवैरर्घ्य रचना स्वकी सलिलनिधिसौहित्यकरणम् त्वदीयाभिर्वाभि सवजननिवाचा स्तुतिरियं धन्यवादः